नमस्ते भगिनी। नमस्ते भगिनी। ओम श्री गुरुभ्यो नमः। ओम श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम्। वैवत्स्वताख्यमनुपुत्र नभागजातनाभागनामक नरेन्द्र सुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्रार्थपारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत् परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुद्धो धृतजटो विततानकृत्याम् कृत्याञ्च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेषभुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन् दथैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानः मृते प्रोचे भवान् मृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान् वितमेव मान्यं याह्यम्बरीषपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च संशन् राजा प्रतीक्ष्य मुनिमेकसमाम नाश्वान् सम्भोज्य साधु तमृषि विसृजन् प्रसन्नं भक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेश पायाः नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते. Only one on the floor, Bhagini. 10.3. 10.3 भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत्. Yes, you said something different. Instead of bhuktva, you said something different. Now correct. Very well.
Namaste, Namaste, Bhagini. Bhagini. Yes. Atta Trayastrimshatamam Dashakam Ambarishopakhyanam Vaivasvathakya Manuputra Nabhagajata Nabhaga Narendra Sutombarishaga Sapdarnavavrita Mahit Dayito Fireme Svatsangishu Tvayicha Magnamana Sadaiva त्वत्प्रीतये सकलमेव विदन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादं येनास्य याचन मृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारं सद्वादशी व्रतमतो भवतर्चनार्थं वर्षं ददौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिं तत्राथ पारणदिने भवतर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृत्तश्च स नृपेण परातिशीलः मन्दं जगाम यमुना नियमान् विधास्यन् राज्ञातपारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदत दिव्यदृशा विजानन् क्षिप्यन् कृतो धृतजटो विततान कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतेर्न पदा च कम्पे त्वद्भक्तपादमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन्मुनिमन्वधावेत् धावन्नशेषभुवनेषु भिया स पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमधिलङ्घयतीत्यपास्तः सर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिर्नमन्तम् प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान् विदमेव मान्यं याह्यम्बरीश पदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवतस्त्रमसावनौषीत् चक्रे गते मुनिरदात किलाशिषोष्मै त्वद्भक्तिमाकसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेघ समामनाश्वान् सम्भोज्य साधु तं ऋषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेश पायाः नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते. Very good, Bhagini. Only 1.1 and 2. Can you say one more time? 1 point. First sloka. First line and second line. वैवस्वताख्य मनुपुत्र न भागजात न भागनामक नरेन्द्र सुतोम्बरीशः. Okay, Bhagini. Vaivasvatakya ki ik mattum mahaprana, but I started ta, but you said it correctly. Dhanyavada. धन्यवाद भगिनी. Dhanyavada, Bhagini. Namaste, Bhagini. You are. Can you unmute yourself, Bhagini? Yeah. Namaste. Namaste, Bhagini. Hatha Triyastrimshattamam Dashakam Ambarisho. Can you say one more time the title, Bhagini?
त्रयस्त्रिंशत्तमं दशकम् अम्बारीषोपाख्यानम् அம்பா கிடையாது பகினி, அம்பரீஷோபாக்கியானம். अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजात नापाक नामक नरेन्द्र सदोम्बरीषक சதோம்பு இல்ல, சுதோம். சுதோம். सुतोम्परीषक सप्तार्णवावृतमहीतयितोऽपि रेमे त्वत्सङ्ख्युषु त्वयि च मग्नमना सतैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्तैव देव न चिरात् पृथा प्रसादम् येनास्य याचनमृतोऽप्यप्रेक्षणार्थम् चक्रं भवान् परिविततार सहस्रदारम् सत्त्वादशी व्रतमतो भवदर्शनार्थं वर्षं ततौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा मगति वितन्वन् भूजान्त्वितेषु विसृजन् पशु षष्टिकोटिम् तद्रादपारणदिने भवदर्शनान्ते दुर्वाससास्य मुनिना भवनं प्रभेते भोक्तुं वृतश्च स निरुपेण परार्तिशीलग मन्दं जगाम यमुनान् नियमान् वितास्यन् राज्ञादपारणमुहूर्तसमाप्तिकेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिः ततः दिव्यदृशा विजानन् शिभ्यन् कृतो धृतजटो विततान कृत्याञ्च तामसितरां भुवनं दहन्तीम् अग्रे विवीक्ष निरुपदिर्न पदाच्च कम्पे त्वद्भक्तपादमभिवीक्ष्य सुदर्शनं ते कृत्यानलं शलभयन् मुनिमन् बधावीत् दावन्न शेष भुवनेश प्यास पश्यन् विश्वत्र चक्रमभिते गतवान् विरिञ्छम् चक्काल चक्रमधिलङ्क्यतीत्यपास्तक शर्वैययौ सश्च भवन्त ममन्त तैव भूयो भवन् निलयमेत्य मुनिन्नमन्तम् प्रोचे पवानहं ऋषेणनुभक्तदासक ज्ञानं तपश्च विनयान्वितमेव मान्यं याम्यहं बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवतस्त्रमसावनौषीत् चक्रे गदे मुनिरता तकिलाशि शोष्मै त्वद्भक्तिमाकसि कृतेऽपि कृपाञ्च शंसन् राजा प्रदीक्ष्य मुनिमेघसमामनाश्वान् सम्भोज साधु तं ऋषु विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वि ततोऽपि दृढं हृदोऽभूत् सायुज्यमाप स च मां भुवनेश पायाः नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते Very good, Bhagini. Second, 2.3 and 4. Can you say it one more, Bhagini? 2.3 and 4 Bhagini? 2, 3 and 4. येनास्य याचन मृतेभ्य भ्रक्षणार्थं चक्रं भवान् प्रविततार सहस्रदारम्. Okay. 3.1 Bhagini? 3.1 सद्वादशी व्रतमतो भवदर्शनार्थं. One more time, sir, Bhagini? सद्वादशी व्रतमतो भवदर्शनार्थं. Chakara. 4.1 Bhagini? दद्राथ तत्राथ पारणदिने भवदर्शनान्ते. Chakara, just to make sure you say Today specifically I noted down and reading. Very good. 7.3 Bhagini?
7.3. Yeah. Tattala No, chakra. tattila. Kakara bagini. Kakala chakra madilangayati. Chakkala chakra. No, cha கிடையாது bagini. Kakkala, sorry. Okay. Kakkala chakra madilankya titya pastaka. Very good. 8.4 bagini. 8.4. Yagyam parisha padameva bhajeti bhuman. Okay. 10.2 and 10.4. Sambojya satu tam rishu virujan. Tam கிடையாது bagini. அது im and ru mru. Tamrushim. Tammanu, you don't say that word. Tamrushim, okay. That is a mru. Okay. Mru. Tamrushim, okay. Tamrushu visrujan prasannam, okay. 10.4. Sayucha mapa cha sa mam pavanesha payaha. In the flow you said Pavanesha. Okay. ಧನ್ಯವಾದಗಳು.